ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु चातुरर्थिकप्रकरणे भवामः। अस्य प्रकरणस्य अस्माकं क्रमे अष्टमः पाठः गतपाठः प्रवृत्तः। तत्र अस्माभिः नद्यां मतुप इत्यतः आरभ्य सूत्राणि पठितानि। गतपाठे अस्माभिः किं किं पठितं तस्य स्मारणं तत्र अस्माभिः निश्चयेन करिष्यते, परन्तु ततः पूर्वम् अस्माकं विगतपाठे काचित् शङ्का आसीत्। तत्र ठक्छौ च इति सूत्रपठनवेलायां तस्य सूत्रस्य किञ्चित् अत्र भवतां पुरतः स्पष्टीकरणं कर्तुम् इच्छामि। तत्रापि एकस्मिन् प्रयोगे अस्माकं काचित् शङ्का आसीत्। तस्य प्रयोगस्य समाधानम् अस्माभिः प्राप्तं, परन्तु तत्र समस्या का आसीत् ताम् एकवारं पुनः वदामि। ठक्छौ च इति सूत्रे शार्करम् इति खलु रूपं, षष्ठं रूपं। तत्र अस्माकं जिज्ञासा आसीत् यत् शर्करा क इत्यवस्थायां शर्करा इत्यत्र रेफात् परतः विद्यमानः यः आ इति वर्णः अस्ति सः ह्रस्वं कथं प्राप्नुयात् इति चेत् पुंवद्भावः तत्र न भवति। सत्यं, कोऽपि विधिः तादृशः नास्ति येन तत्र पुंवद्भावः क्रियेत। किञ्च उपसर्जनह्रस्वोऽपि तत्र न भवति गोस्त्रियोरुपसर्जनस्य इत्यनेन। कुतः? शर्करा इत्यस्य उपसर्जनत्वमेव नास्ति। समीचीनम्। अतः तत्र विद्यमानस्य आ इत्यस्य ह्रस्वविधानं केन इति चेत् तत् सूत्रम् अस्माभिः पठितम् अस्ति पूर्वं, परन्तु प्राप्तिव्याजेन तत् सूत्रं पठितम् अस्ति, तस्य उदाहरणं पूर्वं न दृष्टम्। अतः एव अस्माकं तत्र भ्रान्तिः जाता। चिन्ता नास्ति, ये पठन्ति स्वाध्यायं कुर्वन्ति तेषाम् एव एतादृश्यः भ्रान्तयः जायन्ते। अतः परन्तु यदा तस्य समाधानं लभ्यते तदा सर्वदापि चिरं तस्य समाधानं बुद्धौ स्थितं भवति। अतः भवन्तः स्मरेयुः बहुव्रीहिसमासप्रकरणे तत्र समासान्ताः तत्र नैव एतत् अपूर्णीप्रमाण्योः इति पुंवद्भावप्रकरणं यदा पठ्यमानम् आसीत् तत्र सूत्रम् एकं पठितम् अस्माभिः। तसिलादिष्वाकृतसुचः इत्यतः पूर्वं न कपि, ततः अपि पूर्वं सूत्रं केणः इति। तत्र के परे अणः ह्रस्वः स्यात् इति प्राप्ते, अर्थात् तत्र प्रयोगः कल्याणी पञ्चमीकः इति प्रयोगः तत्र साध्यते। तत्र कल्याणी पञ्चमी क इति क प्रत्यये परतः तत्र समासान्तः क प्रत्ययः उक्तः भवति, नद्युतश्च। कल्याणी पञ्चमी क इत्यवस्थायां कल्याणी पञ्चमी इत्यत्र मकारात् परतः यः ईकारः भवति तस्य ह्रस्वः प्राप्तः भवति। केन? केणः इत्यनेन सूत्रेण। तस्य कः अर्थः? के परे अणः ह्रस्वः स्यात्, अणौचङ्ग्युपधाया ह्रस्वः इत्यस्मात् सूत्रात् तत्र ह्रस्वः इत्यनुवर्तते। समीचीनम्। अतः परन्तु तत्र तु केवला प्राप्तिः अस्य दर्शिता। उदाहरणादिकं कदाचित् मया चर्चितं स्यात् इति न स्मरामि, परन्तु तत्र व्याख्यात्रा तावत् उदाहरणं तत्र नोक्तं। तस्य उदाहरणानि तु अग्रे एव इदानीम् उत्तरोत्तरम् आगमिष्यन्ति। अस्माकं पुरतः च उदाहरणं तत्र उपस्थितम् एव वर्तते। अतः तस्मिन् उदाहरणे पश्यन्तु भवन्तः। अस्माकं तत्र शर्करा क वराहादिगणत्वात् प्रकृते नाम कक् इति प्रत्ययः कृतः, तस्य ककारः परतः लभ्यते एव। अतः केणः इत्यनेन तत्र ह्रस्वः विधीयते। सम्यक्। के अर्थात् ककारे परतः अणः
नाम ककारः यदा परतः भवति तदा अणः तत्र ह्रस्वः भवति। अणकः वर्तते, अण तत्र वर्तते शर्करा इत्यत्र विद्यमानः आकारः, अतः तेन ह्रस्वः भवति इति तत्र स्मर्तव्यं। समीचीनं। तर्हि पठितः एव विषयः अस्माभिः पुनः स्मृतः। अत्र धन्यवादान् अहं प्रकटयामि मम गुरवः, मम व्याकरणस्य गुरवः आदरणीयाः प्रातस्मरणीयाः प्रोफेसर् चन्द्रशेखरभट्टवर्याः। यद्यपि विषयः सामान्यः एषः आसीत्, परन्तु सामान्यो वा विषयः यदि न ज्ञातः भवति सः कठिनः एव भवति। एतदर्थमेव गुरवः भवन्ति खलु। अतः गुरुभिः गुरूणां सविधे कथञ्चित् वा शङ्कां सामान्यां वा जटिलां वा धैर्येण स्थापयामः, ते अस्माकं मार्गदर्शनं कुर्वन्ति। अतः तैः उपकृतः अहम्, अपि च मया इदं समाधानं जिज्ञासूनां श्रोतॄणां सविधे भवतां पुरतः उपस्थापितं। तर्हि शार्करम् इत्यपि सिद्धं भवतु। अयं विषयः विगतपाठस्य आसीत्। इदानीं गतपाठस्य विषयः चर्चनीयः। तत्र अस्माभिः किं किं पठितं? नद्यां मतुपु इति पठितं प्रथमतया सूत्रं। तस्य तत्र उदाहरणं पठितम्। इक्षुमती चातुरर्थिकः अयं मतुपु भवति, अतः इक्षुमती इति रूपं तत्र साध्यते। नाम प्रकृतिप्रत्ययद्वारा यदि नदीवाचकः शब्दः सम्पद्यमानः भवति तर्हि। तदनन्तरं सूत्रं पठितम् अस्माभिः मध्वादिभ्यश्च। तत्र मध्वादिगणपठिताः शब्दाः पठिताः, तेभ्यः तत्र मतु प्रत्ययः भवति चातुरर्थिकः इति सूत्र अर्थः दृष्टः। मधुमाम् इति रूपं साधितं पूर्वेण एव सिद्धे। तत्र उच्यते अनद्यर्थः अयमारम्भः इति। नाम नदीवाचकाः न, नदीवाचकभिन्नशब्दानाम् अर्थे गम्यमाने अयम् आरम्भः मध्वादिभ्यश्च इति आरम्भः क्रियते इत्यर्थः। समीचीनं। ततः कुमुदनडवेतसेभ्यो ड्मुतुपु इति सूत्रं पठितं। तत्र कुमुदशब्दात् नडशब्दात् वेतसशब्दात् च ड्मतुपु प्रत्ययः कृतः। क्रमशः कुमुद्वान् नड्वान् वेतस्वान् इत्यादीनि रूपाणि साधितानि। तत्र झयः इत्यनेन सूत्रेण नाम कुमुद्वान् कुमुद्वान् कुमुद् मत् इत्यत्र नड् मत् इत्यत्र झयः इत्यनेन सूत्रेण मकारस्य वकारादेशः। ततश्च वेतस्वान् इत्यत्र तु मादुदहायाश्च मतोर्वयवादिभ्यः इत्यनेन वकारादेशः मकारस्य। तदेतत् सूत्रद्वयमपि झयः अपि च मादुपदहायाश्च मतोर्वयवादिभ्यः, एतत् सूत्रद्वयमपि अस्माभिः अग्रे पठिष्यते। सम्यक्। ततः वार्तिकम् अस्माभिः पठितं तत्रैव। महिषाच्चेति वक्तव्यं। तेन तत्र महिष्मान् इति रूपं साधितं। नाम महिषशब्दादपि मतुप्रत्ययो भवति इति चातुरर्थिकः सः। तदनन्तरं सूत्रं पठितं नडशादाड्वरच् इति। तत्र नडशब्दात् शादशब्दात् च ड्वलच् इति प्रत्ययो भवति इति। अतः नड्वलः शाद्वलः इत्यादीनि रूपाणि साधितानि। तत्र कोशप्रामाण्यपूर्वकमपि नडशब्दस्य शादशब्दस्य च अर्थः दृष्टः, मूले अपि व्याख्यायामपि। एवं किल। तदनन्तरं सूत्रं पठितमस्माभिः शिखायावलच् इति। शिखावलः इति उदाहरणं साधितं। तत्र नाम शिखाः सन्ति अस्मिन् देशे, अथवा शिखाभिः निर्वृत्तं शिखावलम् अथवा शिखावलः इति रूपाणि तत्र अस्माभिः साधितानि। सम्यक्। इतः परम् अस्माभिः तत्र अग्रिमं सूत्रं पठनीयम् अस्ति। एतावान् च विषयः अस्माभिः गतपाठे अष्टमे पाठे पठितः। अयमासीत् तद्धितेषु चातुरर्थिकप्रकरणस्य अष्टमः पाठः। अधुना तद्धितेषु चातुरर्थिकप्रकरणस्य नवमः पाठः आरब्धः भवति। समीचीनं। तत्र
अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं भवति एवम् उत्करादिभ्यश्चः इति। तत्र द्वे पदे उत्करादिभ्यः इति पञ्चमीविभक्तेः बहुवचनान्तं पदं छः छः इति प्रथमान्तं पदं भवति। समीचीनं। तत्र कथं विग्रहः उत्कर आदौ येषां ते उत्करादयः तेभ्यः उत्करादिभ्यः इति। समीचीनं। छः छः इति प्रथमान्तं पदं भवति। अस्तु, नाम अयं छः नाम उत्करादिगणपठितेभ्यः शब्देभ्यः छप्रत्ययः भवति इति तत्र सूत्रस्य अर्थः। अयं च छप्रत्ययः चातुरर्थिकः, परन्तु अस्मिन् उत्करादिगणे के शब्दाः तावत् भवन्ति इति तेषां शब्दानाम् एकवारं पाठं कुर्मः। ते एवम् उत्कर सम्फल शफर पिप्पल पिप्पलीमूल अश्मन् सुवर्ण खलाजिन् टिक कितव अणक त्रैवण पिचुक अश्वत्थ काश क्षुद्र भस्त्र शाल जन्य अजिर चर्मन् उत्क्रोश शान्त खदिर शूर्पणाय श्यावनाय नैवाकव तृण वृक्ष शाक पलाश विजिगीष अनेक आतप फल संपर अर्क गर्त अग्नि वैराणक इड अरण्य निशांत पर्ण नीचायक शंकर अवरोहित क्षार विशाल वेत्र अरीहण खंड वातागार मंत्रणार्ह इंद्रवृक्ष नितान्तवृक्ष आर्द्रवृक्ष। एतावन्तः शब्दाः अत्र वर्तन्ते। सम्यक् भवतु। प्रकृते किं? प्रकृते एकमेव उदाहरणं दत्तं मूले उत्करीयः, अन्यानि अस्माभिः स्वयं साधनीयानि, तावदेव। एवं किल? उत्करीयः, तत्र उत्करशब्दस्य अर्थः अपि अस्माभिः स्पष्टतया ज्ञेयः। किं कथयति कोशकारः? तदेकवारं पश्यामः। उत्करः धान्यादीनां राशीकरणे तृणापसारणे हस्तपादादिविक्षेपे समूहे च एतादृशाः अस्य अर्थाः सन्ति। तदेव यत्र धान्यादीनां प्रसारणं क्रियते, तेषां संरक्षणाय वा शोषणाय वा किमपि। अस्तु, व्याख्याता किं कथयति? देशविशेषः अयम् उत्करेण निर्वृत्तम् इति वा। नाम उत्कराः सन्ति यस्मिन् देशे, सः उत्करीयः, एवं किल? उत्करेण निर्वृत्तं वा अथवा उत्कराणां निवासः वा अथवा उत्करस्य अदूरभवः वा इति सर्वेपि अर्थाः एतेन परिगणिताः वर्तन्ते व्याख्यात्रा। भवतु तर्हि प्रसङ्गानुरोधेन यः कोऽपि चातुरर्थिकः प्रत्ययः नाम चतुरर्थ्यां विद्यमानः कश्चन अर्थः अत्र ग्राह्यः, प्रत्ययविधानं च कर्तव्यं। समीचीनम्। तर्हि किम् आयातम्? उत्कर छ इ आदेशः भत्वात् अलोपः उत्करीय सु सस्यऋत्वे विसर्गे सति उत्करीयः इति सूत्रं सिद्धं भवति। समीचीनम्। अयमेव विशेषः अस्मिन् सूत्रे वर्तते। अन्यान् शब्दान् दृष्ट्वा भवन्तः तत्र अन्येषामपि रूपाणां सिद्धिं कर्तुं शक्नुवन्ति उत्करादिगणे पठितान् शब्दान् दृष्ट्वा। समीचीनं। ततः अग्रिमं सूत्रं नडादीनां कुक्चा इति। तत्र प्रथमं पदं नडादीनां, द्वितीयं पदं कुकु, तृतीयं पदं च इति। तत्र
नडादिः येषान्ते नडादयः एवं रीत्या बहुव्रीहिः उच्यते। कुक् इति प्रथमान्तं च इति अव्ययपदं भवति इति। तत्र किं किम् अनुवर्तते इति चेत् उत्करादिभ्यश्चः अस्मात् छः अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च एतत् सर्वमपि अत्र लब्धं भवति। तत्र कथयति व्याख्यातः नडादिनां छः स्यात् चातुरर्थिकः, नाम सः छः चातुरर्थिकः भवति। प्रकृतेः कुक् च, अपि च प्रकृतिः नाम यस्याः प्रकृतेः कुगागमः कृतः भवति तस्याः नैव यस्याः प्रकृतेः छप्रत्ययः कृतः भवति तस्याः प्रकृतेः कुगागमः भवति, स च कित्वात् अन्तावयवः। समीचीनम्। अग्रे किं कथयति व्याख्यातः कृञ्चा ह्रस्वत्वं चेति मूले द्रष्टव्यम्। आमामाम् अस्तु अस्तु। तत्र नडादीनां कुक् च इत्यस्य आदौ प्रथमतया पठितम् उदाहरणं साधनीयं, परन्तु अत्रापि एकः गणः वर्तते। सः गणः नडादिगणः। नडादीनाम् इत्युक्तं खलु, नड आदौ येषां ते नडादयः तेषां नडादीनाम् इत्युच्यते खलु। अतः नडादिगणे तावत् के शब्दाः इति द्रष्टव्यम्। इति चेत् नड, प्लक्ष, बिल्व, वेणु, वेत्र, वेतस, इक्षु, काष्ठ, कपोत, तृण इति एते शब्दाः। ततश्च गणसूत्रम् एकं वर्तते, कृञ्चा ह्रस्वत्वञ्च तक्षन्नलोपश्च इति गणसूत्रद्वयम् अत्र वर्तते। अतः प्रथमतया तत्र नडकीयम् इति रूपं साधनीयम्। तत्र नडाः सन्ति अस्मिन् देशे इति। सः देशः कः भवति? नडकीयदेशः अथवा नडकीयम् इति पदवाच्यः। नड इति शब्दस्य अर्थविशेषः नाडयति। नडः इति तत्र नडधातुस्तु दृश्यते, नडति इति नडः अथवा नडनः। तत्र नड इति शब्दस्य अर्थः कः स्यात् इति एतदर्थं कोशः तु द्रष्टव्यः एव, तदेव पश्यन्नस्मि। नडः शब्दकल्पद्रुमे अस्ति। नलतृणम् इत्यर्थः, नाम नलस्य तृणम् इति, एवं किल। तर्हि नल इति शब्दस्य कः अर्थः इति चेत् धमनविशेषः, पोटगलः इति अमरकोशे उच्यते। परन्तु नपुंसकलिङ्गे अर्थभेदः स्यात्। पद्मं, कमलस्यापि नाम भवति नल इति, एवं खलु। तर्हि पद्मस्यापि नाम भवति इति कृत्वा तर्हि नडः इत्यस्य कः अर्थः दृष्टः अस्माभिः? नलतृणं। नल नाम कमलं, पद्मं, कमलस्य तृणं, तृणविशेषः नड इत्युच्यते। तर्हि नडाः सन्ति अस्मिन् देशे इति किम् उदाहरणं तत्र? आम्, नडादिनां कुक् च इति उक्तं खलु, नडकीयम् इति उदाहरणं। तत्र व्याख्यात्रा किमुक्तं? आम्, नडादिगणसूत्रं नैव, नडादिभ्यः छः स्यात् चातुरर्थिकः प्रकृतेः कुक् च, तावदेव। नडकीयम् इति उदाहरणविषये किमपि न उक्तम्। अतः अस्तु, वयं साधयामः। नड इत्यस्मात् शब्दात् छ प्रत्ययः, प्रकृतिः च या वर्तते तस्याः कुगागमः कित्वा तन्तावयवः। नड क छ स्थाने ईयादेशः, नड क ईय, नडकीय इति सिद्ध्यति। ततः सुप्रत्ययः सस्य ऋत्विसर्गे सति अथवा नपुंसकलिङ्गे विशेष्यं यदि, तर्हि सु अं पूर्वरूपादिकं विधाय नडकीयम् इति रूपं तत्र भवति सिद्धं। सम्यक्। ततः
अग्रे तत्र गणसूत्रमस्ति खलु, गणसूत्रं कृञ्चा ह्रस्वत्वञ्चेति, कृञ्चा ह्रस्वत्वञ्च इत्युच्यते। नडादिगणसूत्रं कः अर्थः? कृञ्चा शब्दात् छः न, कृञ्चा इति आकारान्तः यः शब्दः तस्मात् शब्दात् छ प्रत्ययः भवति। प्रकृतेः कुक्, प्रकृतेः कुगागमः अपि भवति। आकारस्य ह्रस्वश्च इति। सम्यक्। तर्हि का स्थितिः जाता? रूपं किं साधनीयं? कृञ्चकीयः इति, एवं खलु? तर्हि कृञ्चा शब्दात् च प्रत्ययः, तस्य इ आदेशः, कृञ्चा इत्यस्य च कुगागमः, एवं किल? तर्हि कृञ्चाक् ईय, कृञ्चाकीय इति जातं। कृञ्चाकीय इत्यवस्थायां व्याख्यात्रा उक्तं किम्? आकारस्य ह्रस्वश्च, केन? स एव केणः, एवं किल? नैव नैव नैव, एतेन एव अस्मिन् एव अस्ति खलु। किमुक्तं? सूत्रे एव कृञ्चा ह्रस्वत्वञ्च इति। तर्हि केणः इति किं वक्तुं न शक्यते वा? केणः वस्तुतः वक्तुं न शक्यते, यतः ककारे परे अणः ह्रस्वः भवति। प्रकृते कुगागमः अस्य अणः एव अवयवभूतः, अतः तस्य निमित्तत्वं न स्वीकर्तुं शक्यते। अणः एव अवयवभूतः सः, यदागमपरिभाषया, यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यते, एवं खलु? परन्तु अवयवभूतश्चेदपि आकारात् तु परतः कश्चन कथञ्चित् लभ्यते एव खलु, वा न वा? अपि च केणः इति यद् अस्माभिः उच्यते तत्र किमपि आकारः पदस्य अन्ते एव अपेक्षितः, अपि च तस्य आगमभूतः ककारः न स्यात् यस्य ह्रस्वः वक्तव्यः इति तु न स्यात् खलु। के परतः अणः ह्रस्वः भवति इत्युच्यते तेन। अतः तत्र इदमेव समाधेयं, नाम तद् कुगागमः यस्य विहितः, कस्य विहितः? कृञ्चा इति शब्दस्य विहितः, प्रकृतेः विहितः, तस्य एव अवयवत्वेन निमित्तत्वेन आश्रयितुं न शक्यते। यदि तस्मात् पृथक् स्यात् तर्हि निमित्तत्वेन आश्रयितुं शक्यते स्म, परन्तु अत्र प्रकृते निमित्तत्वेन आश्रयितुं सः न शक्यते इति अत्र दृष्ट्वा ज्ञातं भवति। अपि च अत एव अत्र ह्रस्वत्वमपि सङ्गच्छते खलु, कृञ्चा ह्रस्वत्वञ्च खलु। कृञ्चा इति या प्रकृतिः अस्ति तस्याः कुगागमः छप्रत्ययः तु भवति एव, पुनः प्रकृतेः ह्रस्वत्वमपि भवति इति। अतः कृञ्चकीयः इति रूपं भवति। कृञ्चा क ईय इत्यवस्थायां कृञ्चा इत्यत्र आकारस्य ह्रस्वविधानम्, अकारः तत्र आगच्छति, अतः कृञ्चक ईय, कृञ्चकीय इति रूपं तत्र भवति सिद्धम्। व्याख्यात्रा तत्र उक्तं, विग्रहः उक्तः, कृञ्चाः अस्मिन् सन्ति इत्यादि विग्रहः इति, खलु। अथवा कृञ्चया निवृत्तः अपि कृञ्चकीयः इति अस्माभिः वक्तुं शक्यते। किञ्च कः च अर्थः कृञ्चा इत्यस्य? पक्षिविशेषः खलु चेत् नैव, वीणाभेदः इत्यस्यापि नाम वर्तते। क्रौञ्चपक्षिः अपि कश्चन भवति खलु, सः तु क्रौञ्चः इत्युच्यते। कृञ्चा इत्यपि व्यवहारः अस्ति वा न वा पक्षिणः कृते इति तु द्रष्टव्यं। वीणाभेदः इति कोशकारः तत्र कथयति, अतः तत्सर्वमपि अस्माभिः अत्र बुद्धौ स्थापनीयं भवति उदाहरणस्य अर्थनिर्णयं कर्तुं। सम्यक्। तत्रैव अन्यत् वार्तिकं पठितं, तक्षन्नलोपश्च, क्षन्तव्यः, वार्तिकं न, गणसूत्रम्, अतः एव व्याख्याता कथयति इदमपि गणसूत्रम्। अग्रे कथयति,
इदमपि गणसूत्रम् इत्युक्त्वा तक्षन् शब्दात् छः नाम गणसूत्रस्य अर्थः उच्यते। तक्षन् शब्दात् छः गणसूत्रं च किं तक्षन्नलोपश्च इति। तक्षन् इति शब्दः अस्माकं परिचितः, गतप्रकरणेषु पठितः वर्तते। कुक् नाम तत्र ककारस्य नाम कुकः आगमः भवति कस्य प्रकृतेः। नकारस्य लोपश्च, नकारः च तक्षन् शब्दे यः भवति तस्य लोपः अपि उच्यते। तर्हि कथम् अस्माभिः रूपं किं साधनीयं तत्र तक्षकीयः इति। तक्षन् छ कुगागमः, तक्षन् क छ ईयादेशः, तक्षन् क ईया न लोपः केन प्रकृते यद्वार्तिकं पठ्यमानमस्ति तक्षन्नलोपश्च इत्यनेन तक्षकीयः इति रूपं सिद्धं भवति। सम्यक्। ततः परम् अग्रिमं सूत्रम् अत्र पठ्यते। तच्च एवं किं बिल्वकादिभ्यश्चस्य लुकु इति तत्र कथयति। षाष्ठम् इदं सूत्रं नाम एतत् सूत्रम् अत्रत्यन्नास्ति, षष्ठाध्याये पठितं वर्तते इति। तत्र षष्ठाध्यायस्य चतुर्थपादस्य 53 सूत्रं भवति। बिल्वकादिभ्यः बिल्वकः आदिः यस्य सः यस्य ते बिल्वकादयः तेभ्यः बिल्वकादिभ्यः इति तत्र उच्यते। एवं किल बिल्वका छस्य इति षष्ठीविभक्तेः एकवचनं भवति। छ इति शब्दस्य लुक् इति विधीयमानं प्रथमान्तं भवति। समीचीनं। प्रकृते तत्र बिल्वकादिगणे ये शब्दाः पठिताः वर्तन्ते तान् शब्दान् वयम् आदौ पठामः। ते भवन्ति एवं बिल्व, वेणु, वेत्र, वेतस, इक्षु, काष्ठ, कपोत, तृण एते शब्दाः बिल्वकादिगणे सन्ति। अयं च गणः नडादिगणे अन्तर्भवति। बिल्व, वेणु, वेत्र, वेत इत्यादयः शब्दाः खलु तत्र पठिताः अस्माभिः। एतेव शब्दाः तत्र नाम नडादिगणस्य अन्तर्गणः अयं कः बिल्वकादिगणः। तस्मात् अतः तेभ्यः कथयति नाम छस्य लुक् भवति इत्यर्थः। गणे अपि अन्तर्गणाः भवन्ति अस्माकं ऋषेः पाणिनेः, तथा सः व्यवस्थापनं करोति। ततश्च सूत्रस्य अर्थं पश्यन्तु। बिल्वकादीति नडाद्यन्तर्गत बिल्वादीनां कृतकुक आगमानां निर्देशः इति। नाम बिल्वकादि इत्यनेन शब्देन नाम के शब्दाः बिल्वकादयः ग्राह्याः नाम नडादिगणे पठिताः ते एव कृतकुगागमाश्च येषां कुगागमः कृतः भवति तादृशाः। ककारात् अकारः उच्चारणार्थः इति। बिल्वकादिभ्यश्चस्य लुक् इति। ककारात् अकारः उच्चारणार्थः। कस्मिन् विषये उच्यते इदं व्याख्यात्रा बिल्वक इत्यस्मिन् शब्दे वा तथा कथं तत्र तु तस्य तु अकारान्तता एव अस्ति खलु। ककाराद् उकारः उच्चारणार्थः इति वा कथनीयं वा न वा। बिल्वकादिभ्यश्चस्य लुक् इत्यत्र ककार नाम बिल्वक इति नाम मूलसूत्रे यदि पश्यामः ककारात् अकारः क्व वर्तते चेत् बिल्वकादि इत्यत्र बिल्वक इति यः शब्दः गृहीतः तस्मात् अकारः उच्चारणार्थः इति एतेन उच्यते। परन्तु तस्य उच्चारणार्थत्वेन किं प्रयोजनं। बिल्वक् इति शब्दः न खलु पठितः। बिल्वकादिगणे बिल्वक् इति ककारान्तः शब्दः न खलु पठितः। क्षणमेकम् आमामाम् ककारात् अकारः उच्चारणार्थः सत्यं बिल्व इत्येव शब्दः तत्र पठितः। एवम् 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 एवं
नाम ककारः अपि उच्चारणार्थकः एव तर्हि। नैव तदपि न। किं ककाराद् अकारः उच्चारणार्थः नाम सूत्रे बिल्वकादि इत्यत्र कृत् कुगागमः शब्दः पठितः एषः। वस्तुतः नडादिगणे बिल्वक इति शब्दः न पठितः, बिल्व इत्येव शब्दः पठितः अकारान्तः। तस्य च कुगागमः विधीयते केन? तेन नडादिनां कुक्च इत्यनेन एव तस्य कुगागमः विधीयते, एवं खलु? तर्हि तस्य कुगागमः विधीयते चेत् तर्हि सूत्रं बिल्वका नाम बिल्वक, तत्र बिल्वकादि इत्यत्र ककारः यः सः कुकः ककारः। अतः बिल्वकादिभ्यश्चः इति सूत्रं न श्रूयेत, बिल्वगादिभ्यश्चः इति सूत्रं श्रूयेत। यतः कृतकुगागमः तु ककारान्तः तर्हि सम्पन्नः सः शब्दः, अतः बिल्वक् इति। तर्हि बिल्वकादि इति कथं बिल्वगादि इति खलु वक्तव्यं, बिल्वगादिभ्यश्चस्य लुक् इति। परन्तु तत्र उच्यते कृतकुगागमः यः बिल्वशब्दः बिल्वक् इति, सः प्रकृतसूत्रे अकारेण सहितः पठितः वर्तते। अकारः तत्र उच्चारणसौकर्याय स्वीकृतः वर्तते। अतः बिल्व आदिभ्यः बिल्वादिभ्यः इत्येवं रीत्या तत्र उच्यते। यदि अकारः उच्चारणार्थः न स्वीकृतः स्यात् तर्हि बिल्वगादिभ्यः इति वक्तव्यं स्यात्, तावदेव। अतः उच्चारणस्य सौकर्यं सः बिल्वकादिभ्यश्च इत्यत्र पश्यति इति कृत्वा उच्चारणार्थम् अत्र अकारः आचार्येण स्वीकृतः इति विवेकः। समीचीनम्। तत्र अग्रे कथयति, किं कथयति तत् पश्यामः। तत्र सूत्रार्थं कथयति, तद्धित इति। ततः पूर्वं पश्यन्तु, मूले नडाद्यन्तर्गताः अस्तु तज्जातम्। आम्, नडाद्यन्तर्गताः बिल्वकादयः, अस्य शब्दस्य सिद्धिः अस्माभिः ज्ञाता। तेभ्यश्छस्य लुक् तद्धिते परे, नाम तेभ्यः विहितः यः छ प्रत्ययः तस्य लुक् भवति कदा? तद्धिते परतः एव। यदा तद्धितप्रत्ययः परतः भवति तदा इति। एवं किल? तत्र कथयति व्याख्याता, आपत्यस्य च तद्धितेनाति इत्यतस्तदनुवृत्तेरिति भावः। नाम आपत्यस्य च तद्धितेनाति इत्यतः तद्धिते इत्यस्य अनुवर्तनम् अत्र भवति। अतः अस्य सूत्रार्थे तद्धिते इति पदस्य श्रवणं भवति। अतः एव तत्र उच्यते तेभ्यः छस्य लुक् तद्धिते परे इति। ततः तत्र प्रयोगः साध्यते, बिल्वकीया। तत्र कथं विग्रहः क्रियते? बिल्वाः यस्यां सन्ति सा बिल्वकीया। का? नगरी, कुटी या कापि। एवं किल? तर्हि आदौ बिल्वाः यस्यां सन्ति सा बिल्वकीया इति साध्यते, एवं खलु? अत्रैव खलु चातुरर्थिकः वर्तते। तत्र व्याख्याता कथयति नडादिनां कुक्चति छः। कस्मात् शब्दात्? बिल्वशब्दात्। बिल्वच्छ, यथा नडादिगणे बिल्वशब्दः पठितः। बिल्वञ्च भवन्तः जानीयुः फलविशेषः, आयुर्वेदे औषधविशेषः। अस्तु, किमुच्यते? प्रकृतेः कुक्च, नाम तत्र बिल्व इति शब्दस्य या प्रकृतिः वर्तते, एवं खलु? बिल्व इति तस्य कुगागमः कित्वात् अन्तावयवः, एवं किल? अतः का स्थितिः जायते? बिल्वक् इति। बिल्वक् ईय, बिल्वकीय, टाप् प्रत्ययः ततः दीर्घत्वात् बिल्वकीया इति सिद्ध्यति। सम्यक्। अग्रे उच्यते बिल्वकीया, मूले उक्तं तस्यां भवाः बैल्वकाः। तत्र कथयति बिल्वकीया शब्दात् भवार्थे अण् इति। तत्र भवः इत्यस्मिन् अर्थे अण् प्रत्ययः भवति। अथ बैल्वकीया
अण बैल्वकीया नैव बिल्वकीया अण णित्वात् आदिवृद्धिः बैल्वकीया अण एवं किल। ततश्च तादृशे अणि परतः छस्य लुक् केन बिल्वकादिभ्यश्छस्य लुक् किमुक्तं नडाद्यन्तर्गता बिल्वकादैः तेभ्यश्छस्य लुक् स्यात् नाम तेभ्यः विहिताः यः छकारः तस्य लुक् भवति। तर्हि किम् अवशिष्टम्? एवं किल। तर्हि बैल्वका इत्येव खलु अवशिष्टम्। यतः तत्र तस्यां भव इत्यनेन बैल्वका इति साधितं वा न वा। तद् बिल्वकीया शब्दात् भवार्थे अण प्रत्ययः कृतः खलु। बैल्वकीया अण इति स्थितिः जाता। बैल्वकीया अण इत्यत्र इत्यवस्थायाम् अथवा छ स्थाने यः इ आदेशः कृतः तत्र यस्य स्थाने इ आदेशः कृतः कस्य स्थाने इ आदेशः कृतः छस्य स्थाने इ आदेशः कृतः तस्य छस्य एव लुक् भवति बिल्वकादिभ्यश्छस्य लुक् इत्यनेन एवं किल। अतः छस्य लुक् जातः तर्हि का स्थितिः अवशिष्टा? बिल्वक् अण एवं किल। आदिवृद्धिः तत्र बैल्वक् मेलनेन बैल्वक सुप्रत्ययः सस्य तत्र जस् प्रत्ययः पूर्वसवर्णदीर्घः बैल्वकास् सस्य ऋत्वविसर्गः सति बैल्वकाः इति रूपं सिद्धं भवति इति दृष्टं खलु मूले किमुक्तं नडाद्यन्तर्गणाः बिल्वकादि तेभ्यः छस्य लुक् तद्धिते परे तद्धितप्रत्ययः परतः अपेक्षितः। अतः बिल्वाः यस्यां सन्ति इति बिल्वकीया इति रूपं साध्यते। परन्तु ततः अपि यदि कश्चन भिन्नः अन्यः वा तद्धितप्रत्ययः परतः भवति तदा छस्य लुग् एव भवति। छकारः एव लुप्तः तर्हि तस्य स्थाने विहितः इ आदेशोऽपि न तिष्ठति। अतः बिल्वक् इति रूपमेव सिद्ध्यति एवं किल। छस्येव लुग् उक्तः कुक् तु तथैव तिष्ठति वा न वा। अतः बैल्वक् ईय बैल्वकीय इति रूपं तत्र सिद्धं भवति। समीचीनम्। बिल्वकीया भिन्नः विषयः बैल्वकाः भिन्नः विषयः भवति। एवमेव रूपान्तरं तत्र वर्तते। किं वेत्रकीयाः वैत्रकाः तस्य विग्रहं दर्शयति व्याख्याता। वेत्राणि अस्यां सन्ति इत्यर्थे नडादित्वात् छः इति वेत्र छ प्रकृतेः कुक् च इति भावः। तर्हि प्रकृतेः कुगागमः तत्र वेत्र क् छ इ आदेशः वेत्र क् इया वेत्रकीया इति रूपं सिद्धं भवति। अग्रे वैत्रकाः इति साधनीं खलु। वैत्रकाः इति तत्र उच्यते वैत्रकीयायां भवाः इति अर्थः। नाम तत्र भवार्थे अणप्रत्ययः क्रियते एवं खलु। अतः वैत्रकी शब्दात् वैत्रकीया शब्दात् तत्र अणि छस्य लुक् नाम अणि परतः छकारस्य लुक् भवति। छकारः एव लुप्तः यदि तर्हि इ आदेशोऽपि न भवति इति। तर्हि वेत्रक् इत्येव अवशिष्यते। वेत्रक् अण णित्वात् आदिवृद्धिः वैत्रक् वैत्रक सुप्रत्ययः ततः तत्र जसि सति वैत्रकाः इति रूपं तत्र सिद्धं भवति इति। समीचीनम्। एवमेव अन्येपि तत्र शब्दाः गणे पठिताः सन्ति। तेभ्यः अपि एतेषां नाम भिन्नानाम् अन्येषामपि रूपाणां सिद्धिं वयं ज्ञातुं शक्नुमः इत्यर्थः। सम्यक्। तत्र अधुना अग्रे किमुच्यते चेत् अग्रे उच्यते छस्य किम् इति। अर्थात् सूत्रे बिल्वादिभ्यश्छस्य लुक् इति खलु उच्यते। तत् कुतः उच्यते एवं किल। तत्र व्याख्याता कथयति एभ्यः परस्य छस्य एव सम्भवः इति प्रश्नः।
मम नाम बिल्वकादिभ्यः परतः कथञ्चित् नडादिनां कुक् च इत्यनेन सूत्रेण छप् प्रत्ययः तु लभ्यते एव खलु। अतः तस्यैव लुक् भविष्यति। बिल्वादिगणेभ्यः पठितेभ्यः शब्देभ्यः परेभ्यः परतः प्रत्ययान्तरं तु किमपि नोक्तं खलु, छ एव उक्तः वर्तते खलु। अथ बिल्वकादिभ्यः लुक्, बिल्वकादिभ्यो लुक् एतावदेव कुतो नोच्यते? छस्यति विशेषेण कुतः उच्यते? तदर्थं तत्र मूले उच्यते छस्य किं छमात्रस्य लुग् यथा स्यात् कुको निवृत्तिर्माभूत्। नाम तत्र विशेषः कश्चन विवक्षितः। नाम केवलस्य छमात्रस्य एव लुक् यथा स्यात्, तत्सन्नियोगशिष्टः यः कुक् वर्तते तस्य लुक् न स्यात्, एवं किल। यतः नडादिनां कुक् चैतन्येन किमुच्यते? तत्र नडादिगणपठिताः ये सन्ति शब्दाः तेभ्यः छप्, तत्र छप् प्रत्ययः भवति, पुनः प्रकृतेः कुगागमः अपि भवति इति खलु उच्यते, एवं किल। तर्हि तत्र नाम छप् प्रत्ययसन्नियोगेन कुगागमः अपि तत्र भवति इति। यदि छस्य इति नोच्येत बिल्वकादिभ्यः लुक् इति यदि उच्येत तर्हि तत्र उच्यते कुको निवृत्तिर्माभूत्। तर्हि बिल्वकादिभ्यश्छस्य लुक् इति उच्यते इत्यत्र छस्य इति नोच्यते, तर्हि छस्यापि लुक् भविष्यति, तत्सन्नियोगशिष्टः यः वर्तते कुक् तस्यापि निवृत्तिः भविष्यति। परन्तु कुकः निवृत्तिः नापेक्षिता, केवलस्य छस्य एव निवृत्तिः अपेक्षिता। कुक् तथैव तिष्ठतु इति विशेषेण यस्य लुक् अपेक्षितः तस्य स्फुटतया सूत्रे तत्र ग्रहणं कृतं छस्य इति वचनेन, एवं किल। अग्रे कथयति अन्यथा सन्नियोगशिष्टानाम् इति कुगपि निवर्तेत। तत्र काचित् परिभाषा वर्तते। का परिभाषा? सन्नियोगशिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति न्यायेन इत्यर्थः। एषा परिभाषा वर्तते, सप्ताशीतितमी परिभाषा वर्तते इति। सन्नियोगशिष्टानां ये सन्नियोगशिष्टाः भवन्ति तेषाम्, एवं किल। सहवा प्रवृत्तिः सहवा निवृत्तिः, अर्थात् येषां सह एकस्मिन्नेव समये विधानं जातं वर्तते तेषां यदि तयोः अथवा तेषु कस्यचित् यदि निवृत्तिः भवति तर्हि तन्नियोगशिष्टानामपि निवृत्तिः भवति। यतः प्रकृते छ प्रत्ययस्य योगे सति कुगागमः कृतः वर्तते, अतः छ प्रत्ययस्य कृते सन्नियोगशिष्टः भवति कुक् इति, एवं किल। सन्नियोगशिष्टत्वं नाम तदेव सः नियोगः वर्तते येषां, नाम नियोगः नाम निबन्धनं विधानं। छप् प्रत्यये सति एव कुगागमः, छप् प्रत्ययः यदि नास्ति तर्हि कुगागमः न भवति नडादीनाम् इति खलु। अतः तत्र सन्नियोगशिष्टानां सहवा प्रवृत्तिः सहवा निवृत्तिः इति न्यायः। नाम सन्नियोगशिष्टानां प्रवृत्तिः भवति चेत् मिलितानामेव भवति, सहैव भवति। तेषां निवृत्तिः भवति चेदपि सहैव भवति। छप् प्रत्ययः अस्ति चेत् कुगागमः अपि भवति, छप् प्रत्ययः नास्ति चेत् कुगागमः अपि न भवति। सहैव प्रवृत्तिः सहैव निवृत्तिः। एतेषां सन्नियोगशिष्टानां सन्नियोगशिष्टत्वं च प्रकृते छप् प्रत्ययस्य कुकश्च वर्तते, एवं खलु। अतः प्रकृते अस्य न्यायस्य प्रवृत्त्या कुगपि निवर्तेत, नाम छप् प्रत्ययस्य लुकि सति कुकः अपि लुक् स्यात्, परन्तु अपेक्षितः केवलस्य छकारस्य एव लुक्, न तु कुकः लुक्।
अतः विशेषेण तत्र छस्य इति उक्तम्। अन्यथा बिल्लुकादिभ्यः लुक् इति उक्ते सति तु कुगपि गच्छति स्म, तर्हि वैत्रकाः इति रूपं न सिद्ध्यति स्म। वैत्राः इत्येव किमपि अनिष्टं रूपं लभ्यते स्म, एवं खलु। न च बैल्वकाः इति रूपं लभ्यते स्म, बैल्वाः इति अनिष्टं रूपं लभ्यते स्म। अपेक्षितं तु बैल्वकाः वैत्रकाः इत्यत्र कुकः श्रवणम् अपि, एवं किल। अतः छस्य इति ग्रहणं कृतम्। अग्रे उच्यते व्याख्यात्र ननु ढेलोपो कद्र्वाः इत्यतः लोपः इत्यनुवृत्त्या एव सिद्धे लुग्ग्रहणं किमर्थम् इत्यतः। नाम तत्र बिल्वकादिभ्यश्चस्य लुक् इत्यतः पूर्वं ढेलोपो कद्र्वाः इति सूत्रम् अष्टाध्याय्यां पठ्यते। ततः एव लोप इति पदस्य अनुवर्तनं शक्यते खलु। किमर्थं बिल्वकादिभ्यश्चस्य लुक् इति लुक् ग्रहणं, बिल्वकादिभ्यश्चस्य इत्येव उच्यताम्। लुकः ग्रहणं कुतः इत्यतः आह लुग्ग्रहणं सर्वलोपार्थम् इति। लुग्ग्रहणम् उपरि पश्यन्तु, लुग्ग्रहणं सर्वस्यापि लोपार्थं। लोपो हि यमात्रस्य स्यात् इति। नाम लुग्ग्रहणम् एतदर्थं कृतं वर्तते यत् समग्रस्यापि छप्रत्ययस्य लोपः स्यात्। यदि लोपः एव अनुवर्तनम् अत्र स्यात् तर्हि तु छ इत्यस्य यः आदेशः य, तत्र विद्यमानस्य य इति एतावतः भागस्य एव तत्र लुक् स्यात्, इ इत्यस्य न स्यात्। अतः सर्वस्यापि छ प्रत्ययस्य आदेशभूतस्य ईय इत्यस्य लोपः स्यात्। छ अर्थात् ईय इति। तदर्थम् अत्र सति लोपः इत्यस्य अनुवर्तने अपि लुकः ग्रहणं कृतम् इति। तत्र व्याख्याता कथयति, प्रत्ययादर्शनस्यैव लुक् शब्दार्थत्वात् कृत्सनस्य ईयस्य लोपः लभ्यते इति भावः इति। नाम लुक् नाम प्रत्ययस्य अदर्शनं। प्रत्ययः कः? ईय, अर्थात् छ इत्यस्य सकाशात् लब्धः। अतः समग्रस्य एव प्रत्ययस्य तत्र निवृत्तिः भवति यदा लुक् इति कथयामः। लुक् अर्थात् प्रत्ययस्य अदर्शनम् इति। एवं खलु। प्रत्ययस्य लुक्ष्लुलुपः इति वचनात्। लोपः तु केवलम् अदर्शनं। प्रत्ययस्य समग्रतया पूर्णस्य प्रत्ययस्य एव लुक् अथवा श्लु अथवा लुप् भवति इति। अतः लुक् ग्रहणेन प्रकृते समग्रस्यापि प्रत्ययस्य लोपः भवति। कथयति, लोपविधौ तु नैवं लभ्यते। यदि लोपः इत्येव अनुवृत्त्या स्वीक्रियेत तदा तु एतादृशः अर्थः न लब्धः भवति। कुतः? लोपो हीति मूलयुक्तं खलु। लोपो हि यमात्रस्य स्यात्। कथं केवलस्य य इत्यस्य स्यात् तत्र कथयति। नाम चिन्तयन्तु, सूत्रम् एतावदेव अस्ति, बिल्लोकादिभ्यश्चः, बिल्लोकादिभ्यश्चस्य एतावदेव सूत्रमस्ति। तत्र लोपः इत्यस्य अनुवर्तनं स्वीकुर्मः तर्हि कथयति, लोपविधौ सूर्यतिष्यकस्यामस्य मत्स्यानां य उपधायाः इत्यतः य उपधायाः इत्यनुवृत्तौ बिल्लुकादिभ्यः परस्य छादेशभूतस्य ईयस्य उपधाभूतः यः यकारः तस्य लोपः इति अर्थलाभात् यकारमात्रस्य लोपः स्यात्। अवगम्यते? न लोपः आगमिष्यति तत्र सूर्यतिष्यागस्य मत्स्य य उपधायाः इत्यस्मात् य उपधायाः इत्यपि आगमिष्यति। नाम लोपः कर्तव्यः। कस्य लोपः कर्तव्यः इति आकाङ्क्षायां य उपधायाः इत्यस्यापि अनुवर्तनं भविष्यति। नाम उपधाभूतः यः यकारः तस्य लोपः इति भविष्यति। तर्हि तत्र वैत्रकीया अण इत्यवस्थायां वैत्रकीया य इत्यवस्थायां किल वैत्रकीया वेत्रकीया अथवा बिल्वकीया एकत्र चिन्तयितुं शक्यते। बिल्वकीया अण इत्यवस्थायाम् उपधाभूतः यः यकारः तस्य लोपः, एवं किल। बैल्वक् आ
एवं किल। तत्र किम् उक्तं, तस्य लोपः इति अर्थलाभात् यकारमात्रस्य एव लोपः स्यात्, नाम उपधः भूतः यः यकारः तस्य एव लोपः स्यात्। एवं किल। तर्हि स्थितिः का स्यात्? वैत्र बिल्वकीया इत्यस्मात् खलु अण् कृतः अस्माभिः। तर्हि बिल्वकीया अण् इत्यवस्थायां तत्र वस्तुतः बिल्वकीया इत्यत्रापि मूलशब्दः बिल्वकीय इति खलु। तर्हि लोपः इत्यनुवृत्तौ सति बिल्वकादिभ्यश्चस्य लुक् इत्यनेन केवलस्य यकारस्य एव लोपः स्यात्, एवं किल। तर्हि केवलस्य यकारस्य लोपः अर्थात् समग्रस्य छस्य लुक् न, परन्तु तत्र बिल्वकीय इत्यत्र यः यकारः अस्ति तस्य लोपः। तर्हि किम् अवशिष्टं? बिल्वकीय इति खलु तत्र मूलशब्दः। बिल्वकी पुनः अण्, एवं किल। आदिवृद्धिः बैल्वकी अण् भत्वात् अलोपः। बैल्वकी पुनः गुणेन अत्र भाव्यं बैल्वकी इत्यवस्थायाम्, एवं किल। ततः इकारस्य लोपः न स्यात्, नाम ईयादेशः यः अस्ति तत्र विद्यमानस्य केवलस्य यकारस्य एव लोपः स्यात्, अथवा तत्र गुणः प्राप्येत। नाम बैल्वकी अण् इत्यवस्थायां की अनयोः गुणः बैल्वके ततः अयादेशः बैल्वकयः इति अनिष्टः प्रयोगः स्यात् यदि केवलः यकारः एव लुप्तः स्यात्, समग्रः ईय इति प्रत्ययः यदि न लुप्तः स्यात् इति कथयति। य उपधायाः इति अननुवृत्तौ तु, नाम यदि चिन्तयन्तु य उपधायाः इत्यस्य अनुवर्तनं न स्वीकुर्मः तर्हि तु आदेः परस्य यदि ईकारस्य एव लोपः स्यात्, एवं खलु। तर्हि सूत्रं किं? बिल्वकादिभ्यः छस्य बिल्वकादिभ्यश्चस्य इति खलु। तर्हि आदेः परस्य इत्यनेन छकारस्य यः ईयादेशः जातः अस्ति तस्य केवलस्य ईकारस्य एव लोपः स्यात्। तर्हि बिल्वक्य इकारस्य लोपे सति बिल्वक्य ततः अण् बैल्वक्य एवं खलु। तत्रापि अनिष्टता एव प्रसरेत्, अनिष्टानि रूपाणि स्युः। बैल्वक्य अण् इत्यवस्थायाम् अकारस्य लोपः बैल्वक्य इति अनिष्टं रूपं स्यात्, यत्तु नापेक्षितम्। अतः समग्रस्यापि प्रकृते ईय इत्यस्य लोपः स्यात्, तस्य कस्यचित् एकस्य भागस्य लोपः यथा न स्यात् तदर्थं प्रकृते छस्य इति उक्तं। छस्य इति विशेषेण वचनं यत् कृतं तद् विशेषवचनसामर्थ्यात् तु समग्रम् एव प्रत्ययम् अत्र वयं तत्र अदर्शनं प्रति नयामः, अर्थात् समग्रः अपि प्रत्ययः अत्र लुप्तः भवति इत्यर्थः, एवं किल। तर्हि अयम् अस्ति कश्चन विशेषः अत्र। अत एव मूले तत्र लोपो हि यमात्रस्य स्यात् इति उक्तम्। तत्र तत्त्वबोधिनीकारेणापि इत्थमेव उक्तम् अस्ति। तत्र पश्यन्तु, बिल्वकाढेलोपो इत्यतः लोपः इत्यनुवर्तमाने लुग्ग्रहणं व्यर्थमित्याशङ्क्याः सर्वलोपार्थमिति यमात्रस्येति। न च आदेः परस्य ईकारस्य भाव्यम् इति वाच्यं सूर्यतिष्य इत्यतः यकारसम्बद्धस्य एव
लोपस्य इति अनुवर्तनात् इति भावः इति तत्त्वबोधिनीकारेणापि स एव विषयः मूले उक्तः समर्थितः। अतः प्रकृते एतावान् विशेषः एतत् सूत्रगतः सम्पन्नः भवति। बिल्लोकादिभ्यश्च लुक एवञ्च एतस्य सूत्रस्य सम्पन्नेन समाप्त्या तत्र चातुरर्थिकप्रकरणमपि समाप्तं भवति। कथयति व्याख्याता इति तद्धितेषु चातुरर्थिकप्रकरणम्। तत्र मूले अपि इति तद्धितेषु चातुरर्थिकप्रकरणम् इत्युच्यते। एवञ्च चातुरर्थिकप्रकरणस्यास्य एषः नवमः पाठः सम्पन्नतां गतः। अस्मिन् अयं च अन्तिमः पाठः, प्रकरणं च इदं समाप्तिम् अगात्। अग्रिमे पाठे वयम् अग्रिमं प्रकरणमादाय उपस्थिताः भवामः। तावता अत्रैव उपसंहरणं भवति अस्य प्रकरणस्यापि अद्यतनपाठस्यापि। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः।